श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्दिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयते तरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तिङन्ते यं प्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र तृतीयः पाठः गतपाठः प्रवृत्तः। अस्मिन् पाठे अस्माकं प्राधान्येन लोपसादाचारजापजाभदाः दशगृभ्यभावग्रहायाम् इति सूत्रं प्रवृत्तं। तत्र अस्मिन् सूत्रे लुप इति धातोः लोलुप्यते, सद इति धातोः सासद्यते इति यङन्तानि रूपाणि तत्र दृष्टानि, इत्यादीनि यङन्तानि रूपाणि दृष्टानि। ततः चरफलोश्च इति पठितम्। अनयोः अभ्यासस्य अतः नुक् स्यात् यङ् यङ् लुकोः इति सूत्रस्य अर्थः दृष्टः। तत्रोक्तं नुक् इत्यनेन अनुस्वारः लक्ष्यते, स च पदान्तवद्वाच्यः इति वार्तिकं तत्र पठितं। पदान्तवद्भावस्तु वापदान्तस्य इत्येतस्य प्रवृत्त्यर्थम्, अत एव उक्तं वापदान्तस्य इति यथा स्यात्। ततः उत्परस्यातः इति पठितं। तत्र चरफलोरभ्यासस्य अभ्यासात् परस्य अतः उत् स्यात् यङ् यङ् लुकोः इति सूत्रस्य अर्थः दृष्टः। हलिच इत्यनेन दीर्घे सति चञ्चूर्यते, चञ्चूर्यते इत्यादीनि रूपाणि, पुनश्च पंफुल्यते इत्यादीनि च रूपाणि तत्र साधितानि। लुपसदेति सूत्रे जपजबहादीनां नुमागमविशेषः जपजभदः दश भञ्जपशाञ्च इत्यनेन अस्माभिः पठितः। येषाम् अभ्यासस्य नुक् स्यात् यङ् यङ् लुकोः इति सूत्रस्य अर्थः तत्र दृष्टः। गर्हितं जपति जञ्जप्यते इत्यादि। तत्र दह धातोः दन्दैः जभ धातोः जञ्जप्यते, दह धातोः जभ धातोः जञ्जभ्यते, दह धातोः दन्दह्यते, दश धातोः दन्दश्यते, भज धातोः बम्भज्यते, पश धातोः पम्पश्यते इति इमानि रूपाणि इत्यादीनि रूपाणि गते पाठे अस्माभिः उक्तानि, साधितानि। तदनन्तरं लुपसदेति सूत्रे अन्तिमः धातुः गृ निकरणे तत्र भावग्रहायामेव यङ् भवति इति यदुक्तं तद्धातु विषये अग्रे ग्रो यङि इति सूत्रं पठितुम् अस्माभिः आरब्धम्। अस्य सूत्रस्य पदविभागः अनुवृत्तिविचारः च एव गते पाठे अस्माभिः कृतः। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थम् आसन्। तत्र जपजभ चरफलोश्च इत्यत्र यदनुवृत्तं तत्सर्वम् इहापि अनुवर्तते, एवं खलु। अग्रे उक्तं तदाह येषामिति इत्यादीति जञ्जभ्यते, दन्दह्यते, दन्दश्यते, बम्भच्यते, पम्पश्यते, पसधातुर्दन्त्यान्त्यः
सौत्रो गत्यर्थः इति माधवः तालव्यान्त इति काशिका ग्रोयङि गृ इत्यस्य ग्र इति षष्ठ्येकवचनं कृपो रोलः इत्यतः रोल इति अनुवर्तते तदाह इति एतावत् पर्यन्तश्च व्याख्याभागः अस्माभिः गते पाठे पठितः। अयम् अस्मत्क्रमे यङ् प्रकरणस्य तृतीयः पाठः प्रवृत्तः अभूत्। अधुना तावत् अस्माकं क्रमे यङ् प्रकरणस्यास्य चतुर्थः पाठः तत्र आरब्धो भवति। तत्र अग्रे कथयति व्याख्याता गिरतेरित्यादि नाम अस्य सूत्रस्य अर्थः ग्रोयङि इत्येतस्य अर्थः उच्यमानः वर्तते। गिरते रेफस्य लत्वं स्यात् यङि इति। ग्रहितं गिलति जेगिल्यते इति तत्र रूपं साध्यते। लुपसदेत्यादिना सूत्रेण गृ धातोः यङ् ऋत् धातोः इत्यनेन सूत्रेण इदादेशः ऋवर्णस्य इदादेशः स च रपरः सन् प्रवर्तते। ततः गिर य इति जायते। ग्रोयङि इत्यनेन सूत्रेण लकार रेफस्य लत्वं विधीयते। गिल य गिल गिल य गि गिल य गुणो यङ् लुकोः गे गिल य ततः पूर्वमभ्यासकार्यं जी गिल य जे गिल य जे गिल्य इति अत्र यङन्तः धातुः सिद्धो भवति। अस्य ञङः यङन्तस्य जेगिल्य इत्येतस्य रूपाणि वयं वदामः। तत्र लटि जेगिल्यते जेगिल्येते जेगिल्यन्ते जेगिल्यसे जेगिल्येथे जेगिल्यध्वे जेगिल्ये जेगिल्यावहे जेगिल्यामहे लिटि अत्रापि यस्य हलः इत्यस्य प्रवृत्तिः भवति। यतोहि हलः परतः यङ् अस्ति अतः। जेगिलाञ्चक्रे जेगिलाञ्चक्राते जेगिलाञ्चक्रिरे जेगिलाञ्चक्रिषे जेगिलाञ्चक्राथे जेगिलाञ्चक्रिड्वे जेगिलाञ्चक्रे जेगिलाञ्चक्रिवहे जेगिलाञ्चक्रिमहे भुविरिटि जेगिलां बभूव जेगिलां बभूवतुः जेगिलां बभूवुः जेगिलां बभूविथ जेगिलां बभूवथुः जेगिलां बभूव जेगिलां बभूव जेगिलां बभूविव जेगिलां बभूविम असिरिटि जेगिलामासा जेगिलामासतुः जेगिलामासुः जेगिलामासिथ जेगिलामासथुः जेगिलामासा जेगिलामासा जेगिलामासिव जेगिलामासिम लुटि जेगिलिता जेगिलितारौ जेगिलितारः जेगिलितासे जेगिलितासाथे जेगिलिताद्वे जेगिलिताहे जेगिलितास्वहे जेगिलितास्महे लृटि जेगिलिष्यते जेगिलिष्येते जेगिलिष्यन्ते जेगिलिष्यसे जेगिलिष्येथे जेगिलिष्यद्वे जेगिलिष्ये जेगिलिष्यावहे जेगिलिष्यामहे लोटि जेगिल्यतां जेगिल्येतां जेगिल्यन्तां जेगिल्यस्व जेगिल्येथां जेगिल्यध्वं जेगिल्यै जेगिल्यावहै जेगिल्यामहै लङि अजेगिल्यता अजेगिल्येताम् अजेगिल्यन्त अजेगिल्यथाः अजेगिल्येथाम् अजेगिल्यध्वम् अजेगिल्ये अजेगिल्यावहे वहि अजेगिल्यामहि विधिलिङ्गलकारे जेगिल्येता जेगिल्येयातां जेगिल्येरन् जेगिल्येथाः जेगिल्येयाथां जेगिल्येध्वम्
जेगिल्ये जेगिल्येया जेगिल्येवहि जेगिल्येमहि आशीर्लिङ्गि जेगिलिशिष्ट जेगिलिशीयास्तां जेगिलिशीरं जेगिलिशिष्ठाः जेगिलिशीयास्थां जेगिलिशीध्वं जेगिलिशीय जेगिलिशीवहि जेगिलिशीमहि लुङि अजेगिलिष्ट अजेगिलिशाताम् अजेगिलिशतः अजेगिलिष्ठाः अजेगिलिशाथाम् अजेगिलिध्वम् अजेगिलिषि अजेगिलिष्वहि अजेगिलिष्महि लृङि अजेगिलिष्यत अजेगिलिष्येताम् अजेगिलिष्यन्त अजेगिलिष्यथाः अजेगिलिष्येथाम् अजेगिलिष्यध्वम् अजेगिलिष्ये अजेगिलिष्यावहि अजेगिलिष्यामहि इति अत्र रूपाणि भवन्ति। अग्रे व्याख्याता कथयति दा पा सा एभ्यः यङि विशेषमाः घुमास्थेत्यादि घुमास्था इति च सूत्रम् अस्माभिः पूर्वं पठितं वर्तते। येषामातः ईत् स्यात् येषां नाम घुमादीनाम् ईत् स्यात् हलादौ ङित्यार्धधातुके ङिति आर्धधातुक लकारविषय एव अयं भवति इत्यपि स्मर्तव्यम्। समीचीनं। ततः तत्र कथयति मूले घुमास्था इति ईत्वं गुणः देदीयते दा धातुः भवति डुनाय धारणपोषणयोः घुसञ्ज्ञकः भवति दा या या अर्थात् यङ् दा या ततः नैव यङि परतः एव ईत्वं द्वित्वं तु अनन्तरं एवं खलु दी य दीदी य अभ्यासगुणः देदी या देदीया इति धातुः सिद्धो भवति। एवं खलु अस्य रूपाणि वदामः लटि देदीयते देदीयेते देदीयन्ते देदीयसे देदीयेथे देदीयध्वे देदीये देदीयावहे देदीयामहे लिटि देदीयाञ्चक्रे देदीयाञ्चक्राते देदीयाञ्चक्रिरे देदीयाञ्चक्रिषे देदीयाञ्चक्राथे देदीयाञ्चक्रिध्वे देदीयाञ्चक्रे देदीयाञ्चक्रिवहे देदीयाञ्चक्रिमहे भूलिटि देदीयां बभूव देदीयां बभूवतुः देदीयां बभूवुः देदीयां बभूविथ देदीयां बभूवथुः देदीयां बभूव देदीयां बभूव देदीयां बभूविव देदीयां बभूविम असिलिटि देदीयामास देदीयामासतुः देदीयामासुः देदीयामासिथ देदीयामासथुः देदीयामासा देदीयामासा देदीयामासिव देदीयामासिम लुटि देदीयिता देदीयिता देदीयितारौ यतोहि अत्र यः यङ् अस्ति सः हलः परतः नास्ति अतः अत्र यस्य हलः इत्यस्य प्रवृत्तिः न भवति। सम्यक् देदीयिता देदीयितारौ देदीयितारः देदीयितासे देदीयितासाथे देदीयिताध्वे देदीयिताहे देदीयितास्वहे देदीयितास्महे लृटि देदीयिष्यते देदीयिष्यन्ते नैव पुनः वदामि देदीयिष्यते देदीयिष्येते देदीयिष्यन्ते देदीयिष्यसे देदीयिष्येथे देदीयिष्यध्वे देदीयिष्ये देदीयिष्यामहे देदीयिष्यामहे ततः लोटि देदीयतां देदीयेतां देदीयन्तां देदीयस्व देदीयेथां देदीयध्वं देदीयै देदीयावहै देदीयामहै लङि अदेदीयत अदेदीयेताम् अदेदीयन्त अदेदीयथाः अदेदीयेथाम् अदेदीयध्वम् अदेदीये अदेदीयावहि अदेदीयामहि विधिलिङि देदीयेत देदीयेयातां देदीयेरन् देदीयेथाः देदीयेयाथां देदीयेध्वं देदीयेय देदीयेवहि देदीयेमहि आशीर्लिङि
देदीयिषिष्ट देदीयिषीयास्तां देदीयिषीरन् देदीयिषिष्ठाः देदीयिषीयास्थां देदीयिषीढ्वम् देदीयिषीय देदीयिषीवहि देदीयिषीमहि लुङि अदेदीयिष्ट अदेदीयिषाताम् अदेदीयिषत अदेदीयिष्ठाः अदेदीयिषाथाम् अदेदीयिढ्वम् अदेदीयिषि अदेदीयिष्वहि अदेदीयिष्महि लृङि अदेदीयिष्यत अदेदीयिष्येताम् अदेदीयिष्यन्त अदेदीयिष्यथाः अदेदीयिष्येथाम् अदेदीयिष्यध्वम् अदेदीयिष्ये अदेदीयिष्यावहि अदेदीयिष्यामहि इति अत्र रूपाणि भवन्ति। अग्रे पाधातोः पेपीयते इत्युक्तम् अत्रापि तथैव पा इत्यस्मात् यङ् गुमास्थागापाजहातिसाङ्घलीति एतेन हलिपरतः अत्र मया पूर्वम् उक्तम् आर्धधातुकलकारविषयः एव अयं तथा न यङम् आर्धधातुकम् आदाय अत्र अस्य प्रवृत्तिः सर्वस्मिन्नपि लकारे भवति इति भावः सर्वत्रापि यङि परतः भवत्येव इति भावः ज्ञान्तात् पुनः निमित्ते परतः किमपि कार्यं निर्णेतुं शक्यते यथा यस्य हलः इत्यादिकम् अस्तु आम् तर्हि घुमास्थागापाजहातिसाङ्घलित्यनेन ईत्वे सति पी य पापाने धातुः भवति अयं पी य पीपीय पिपीय अभ्यासगुणः पेपीय ह्रस्वः अपि विधेयः ततः गुणः विधेयः अस्तु पेपीय इति यङन्तः धातुः भवति अस्य लटिरूपाणि वदामः पेपीयते पेपीयेते पेपीयन्ते पेपीयसे पेपीयेथे पेपीयध्वे पेपीये पेपीयावहे पेपीयामहे लिटि तत्रापि क्रीलिटि पेपीयाञ्चक्रे पेपीयाञ्चक्राते पेपीयाञ्चक्रिरे पेपीयाञ्चकृषे पेपीयाञ्चक्राथे पेपीयाञ्चकृड्वे पेपीयाञ्चक्रे पेपीयाञ्चक्रिवहे पेपीयाञ्चक्रिमहे भुविलिटि पेपीयां बभूव पेपीयां बभूवतुः पेपीयां बभूवुः पेपीयां बभूविध पेपीयां बभूवथुः पेपीयां बभूव पेपीयां बभूव पेपीयां बभूविव पेपीयां बभूविम असिलिटि पेपीयामास पेपीयामासतुः पेपीयामासुः पेपीयामासिथ पेपीयामासतुः पेपीयामास पेपीयामास पेपीयामासिव पेपीयामासिम लुटि पेपीयिता पेपीयितारु पेपीयितारः पेपीयितासे पेपीयितासाथे पेपीयिताध्वे पेपीयिताहे पेपीयितास्वहे पेपीयितास्महे लृटि पेपीयिष्यते पेपीयिष्येते पेपीयिष्यन्ते पेपीयिष्यसे पेपीयिष्येथे पेपीयिष्यध्वे पेपीयिष्ये पेपीयिष्यावहे पेपीयिष्यामहे लोटि पेपीयतां पेपीयेतां पेपीयन्तां पेपीयस्व पेपीयेथां पेपीयध्वं पेपीयै पेपीयावहै पेपीयामहै लङि अपेपीयत अपेपीयेताम् अपेपीयन्त अपेपीयथाः अपेपीयेथाम् अपेपीयध्वम् अपेपीये अपेपीये अपेपीयावहे कथम् अपेपीये अपेपीयावहै अपेपीयामहि विलिङि पेपीयेत पेपीयेयातां पेपीयेरन् पेपीयेथाः पेपीयेयाथां पेपीयेध्वम् पेपीयेय पेपीयेवहि पेपीयेमहि आशीर्लिङि पेपीयिषिष्ट पेपीयिषीयास्तां पेपीयिषीरन् पेपीयिषिष्ठाः पेपीयिषीयास्तां पेपीयिषीढ्वम् पेपीयिषीय पेपीयिषीवहि पेपीयिषीमहि अग्रे शेषीयते इत्यस्ति अत्र तु षोऽन्तकर्मणि इति धातुः भवति पूर्वं पठितः अस्माभिः अस्य तदेव आदेच उपदेशेषु इत्यनेन आत्वं भवति यङि परतः गुमास्थकापाजहातिसाङ्घलि इत्यनेन ईत्वं भवति सी या षोपदेशः अयं धातुः अतः आदेशप्रत्ययोः इत्यनेन अभ्यासात् उत्तरखण्डस्य सकारस्य षत्वं भवति
सीय सीसीय सि सीय सेसीय सेषीय सेषीय इति अत्र ङन्तः धातुः सम्पद्यते अस्य लटि शेषीयते शेषीयेते शेषीयन्ते शेषीयसे शेषीयेथे शेषीयध्वे शेषीये शेषीयावहे शेषीयामहे लिटि तत्रापि क्री लिटि शेषीयां चक्रे शेषीयां चक्राते शेषीयां चक्रिरे शेषीयां चक्रिषे शेषीयां चक्राथे शेषीयां चक्रिध्वे शेषीयां चक्रे शेषीयां चक्रिवहे शेषीयां चक्रिमहे भुविलिटि शेषीयां बभूव शेषीयां बभूवतुः शेषीयां बभूवुः शेषीयां बभूविथ शेषीयां बभूवथुः शेषीयां बभूव शेषीयां बभूव शेषीयां बभूविव शेषीयां बभूविम असिलिटि शेषीयामासा शेषीयामासतुः शेषीयामासुः शेषीयामासिथ शेषीयामासतुः शेषीयामासा शेषीयामासा शेषीयामासिव शेषीयामासिम लोटि शेषीयिता शेषीयितारौ शेषीयितारः शेषीयितासे शेषीयितासाथे शेषीयिताध्वे शेषीयिताहे शेषीयितास्वहे शेषीयितास्महे लृटि शेषीयिष्यते शेषीयिष्यते शेषीयिष्येते शेषीयिष्यन्ते शेषीयिष्यसे शेषीयिष्येथे शेषीयिष्यध्वे शेषीयिष्ये शेषीयिष्यावहे शेषीयिष्यामहे लोटि शेषीयतां शेषीयेतां शेषीयन्तां शेषीयस्व शेषीयेथां शेषीयध्वं शेषीयै शेषीयावहै शेषीयामहै लुङि अशेषीयता अशेषीयेताम् अशेषीयन्त अशेषीयथाः अशेषीयेथाम् अशेषीयध्वम् अशेषीये अशेषीयावहि अशेषीयामहि विधिनिः शेषीयेता शेषीयेयातां शेषीयेरन् शेषीयेथाः शेषीयेयाथां शेषीयेध्वं शेषीयेय शेषीयेवहि शेषीयेमहि आशीर्लिङि शेषीयिषीष्ट शेषीयिषीयास्तां शेषीयिषीरन् शेषीयिषीष्ठाः शेषीयिषीयास्तां शेषीयिषीध्वं शेषीयिषीय शेषीयिषीवहि शेषीयिषीमहि लुङि अशेषीयिष्ट अशेषीषाताम् अशेषीषता अशेषीष्ठाः अशेषीषाथाम् अशेषीयिध्वम् अशेषीयिषि अशेषीयिष्वहि अशेषीयिष्महि लृङि अशेषिशिष्य अशेषीयिष्यता अशेषीयिष्येताम् अशेषीयिष्यन्त अशेषीयिष्यथाः अशेषीयिष्येथाम् अशेषीयिष्यध्वम् अशेषीयिष्ये अशेषीयिष्यावहि अशेषीयिष्यामहि इति इमानि अत्र रूपाणि भवन्ति। अग्रे व्याख्याता कथयति शोषूयते इति मूले कथयति विभाषाश्वेः टुओष्विगतिवृद्धौ इति धातुः भवति। व्याख्याता कथयति श्विधातोर्यङि सम्प्रसारणं तदाश्रयञ्च कार्यं बलवतीति वचनात् सम्प्रसारणे पूर्वरूपे शु इत्यस्य द्वित्वम् एवं खलु शु य अकृसार्वधातुकयोर्दीर्घः इति दीर्घः शूय शूशूय शूय गुणो यङ्लुकोः शोषूय इति भवति सम्प्रसारणपक्षे सम्यक् आम् तर्हि शोषूयते शोषूयेते शोषूयन्ते शोषूयसे शोषूयेथे शोषूयध्वे शोषूये शोषूयावहे शोषूयामहे लिटि शोषूयां चक्रे शोषूयां चक्राते शोषूयां चक्रिरे शोषूयां चक्रिषे शोषूयां चक्राथे शोषूयां चक्रिध्वे शोषूयां चक्रे शोषूयां चक्रिवहे शोषूयां चक्रिमहे भुविलिटि शोषूयां बभूव शोषूयां बभूवतुः शोषूयां बभूवुः शोषूयां बभूविथ शोषूयां बभूवथुः शोषूयां बभूव शोषूयां बभूव शोषूयां बभूविव शोषूयां बभूविम असिलिटि शोषूयामासा शोषूयामासतुः शोषूयामासुः शोषूयामासिथ शोषूयामासथुः शोषूयामासा शोषूयामासा शोषूयामासिव शोषूयामासिम लुटि शोषूयिता शोषूयितारौ शोषूयितारः शोषूयितासे शोषूयितासाथे शोषूयिताध्वे शोषूयिताहे शोषूयितास्वहे शोषूयितास्महे लृटि
शोषूयिष्यते शोषूयिष्येते शोषूयिष्यन्ते शोषूयिष्यसे शोषूयिष्येथे शोषूयिष्यध्वे शोषूयिष्ये शोषूयिष्यावहे वही शोषु नैव वहे शोषूयिष्यामहे लोटी शोषूयतां शोषूयेतां शोषूयन्तां शोषूयस्व शोषूयेतां शोषूयध्वं शोषूयै शोषूयावहै शोषूयामहै लङि अशोषूयता अशोषूयेताम् अशोषूयन्ता अशोषूयथाः अशोषूयेथाम् अशोषूयध्वम् अशोषूये अशोषूया वही अशोषूयामहि विधिलिङ्गि शोषूयेता शोषूयेयातां शोषूयेरन् शोषूयेथाः शोषूयेयाथां शोषूयेध्वम् शोषूयेया शोषूये वही शोषूयेमहि आशीलिङ्गि शोषूयिशिष्ठ शोषूषीयास्तां शोषूयिषीयास्तां शोषूयिषीरन् शोषूयिशिष्ठाः शोषूयिषीयास्तां शोषूयिषीध्वं शोषूयिषीय शोषूयिषी वही शोषूयिषीमहि लुङि अशोषूयिष्टा अशोषूयिषाताम् अशोषूयिषता अशोषूयिष्ठाः अशोषूयिषाथाम् अशोषूयिध्वम् अशोषूयिषि अशोषूयिष्वहि अशोषूयिष्महि लृङि अशोषूयिष्यता अशोषूयिष्येताम् अशोषूयिष्यन्ता अशोषूयिष्यथाः अशोषूयिष्येथाम् अशोषूयिष्यध्वम् अशोषूयिष्ये अशोषूयिष्यावहि अशोषूयिष्यामहि इति सम्प्रसारणपक्षे। सम्प्रसारणाभावपक्षे तु तत्र शेष्वीयते इति प्रदत्तम् अस्ति। तत्र नाम श्वी यङ् यङि परतः दीर्घः अकृतसार्वधातुकयोर्दीर्घः इत्यनेन श्वीय श्वीश्वीय हलादिशेषः अभ्यासगुणः शेष्वीय अतः शेष्वीयते शेष्वीयेते शेष्वीयन्ते शेष्वीयसे शेष्वीयेथे शेष्वीयध्वे शेष्वीये शेष्वीयावहे शेष्वीयामहे लिटि तत्र शेष्वीयां श्वेष्वीयां चक्रे शेष्वीयां चक्राते शेष्वीयां चक्रिरे शेष्वीयां चक्रिषे शेष्वीयां चक्राथे शेष्वीयां चक्रिड्वे शेष्वीयां चक्रे शेष्वीयां चक्रिवहे शेष्वीयां चक्रिमहे भूलिटि शेष्वीयां बभूव शेष्वीयां बभूवतुः शेष्वीयां बभूवुः शेष्वीयां बभूविथ शेष्वीयां बभूवथुः शेष्वीयां बभूव शेष्वीयां बभूव शेष्वीयां बभूविव शेष्वीयां बभूविम असिलिटि शेष्वीयामासा शेष्वीयामासतुः शेष्वीयामासुः शेष्वीयामासिथ शेष्वीयामासथुः शेष्वीयामासा शेष्वीयामासा शेष्वीयामासिव शेष्वीयामासिम लुटि शेष्वीयिता शेष्वीयितारौ शेष्वीयितारः शेष्वीयितासे शेष्वीयितासाथे शेष्वीयिताध्वे शेष्वीयिताहे शेष्वीयितास्वहे शेष्वीयितास्महे ततः लृटि शेष्वीयिष्यते शेष्वीयिष्येते शेष्वीयिष्यन्ते शेष्वीयिष्यसे शेष्वीयिष्येथे शेष्वीयिष्यध्वे शेष्वीयिष्ये शेष्वीयिष्यावहे शेष्वीयिष्यामहे ततः लोटि शेष्वीयतां शेष्वीयेतां शेष्वीयन्तां शेष्वीयस्व शेष्वीयेथां शेष्वीयध्वं शेष्वीयै शेष्वीयावहै शेष्वीयामहै लङि अशेष्वीयता अशेष्वीयेताम् अशेष्वीयन्त अशेष्वीयथाः अशेष्वीयेथाम् अशेष्वीयध्वम् अशेष्वीये अशेष्वीयावहि अशेष्वीयामहि विधिलिङि शेष्वीयेता शेष्वीयेयातां शेष्वीयेरन् शेष्वीयेथाः शेष्वीयेयाथां शेष्वीयेध्वम् शेष्वीयेया शेष्वीये वहि शेष्वीयेमहि आशीर्लिङि
शेष्वी ईशिष्ट शेष्वी ईशीयास्तां शेष्वी ईशीरन् शेष्वी ईशीष्ठाः शेष्वी ईशीयास्थां शेष्वी ईशीध्वं शेष्वी ईशीय शेष्वी ईशीवहि शेष्वी ईशीमहि लुङि अशेष्वी ईष्ट अशेष्वी ईषाताम् अशेष्वी ईषता अशेष्वी ईष्ठाः अशेष्वी ईषाथाम् अशेष्वी ईध्वम् अशेष्वी ईषि अशेष्वी ईष्वहि अशेष्वी ईष्महि लृङि अशेष्वी ईष्यत अशेष्वी ईष्येताम् अशेष्वी ईष्यन्त अशेष्वी ईष्यथाः अशेष्वी ईष्येथाम् अशेष्वी ईष्यध्वम् अशेष्वी ईष्ये अशेष्वी ईष्यावहि अशेष्वी ईष्यामहि इति इमानि अत्र रूपाणि भवन्ति। ततः ञङि च इति सूत्रं पूर्वं पठितं खलु अस्माभिः। किमुक्तं तत्र अर्तेः संयोगादेश्च ऋतः गुणः स्यात् यङि यङ्लुकि च। अतः संयोगादिः ऋदन्तश्च धातुः अधुना अग्रे पठ्यमानः वर्तते। स्मृ इति स्मृचिन्तायाम् इति धातुः पूर्वं स्मरति स्मरतः स्मरन्ति इत्यादि रूपाणि तत्र पठितानि। तत्र क्रियासमविहारे यङि स्मृ यङ् यङि च इत्यनेन गुणः भवति। तद् व्याख्याता कथयति स्मृ य इति स्थिते संयोगादित्वात् यङि च इति परत्वात् गुणे रपरत्वे द्वित्वे का स्थितिः जायते। आम् स्मर स्मर य स्म स्मर य दीर्घोकितः इति अभ्यासदीर्घः स्म अभ्यासहरस्वे सति तु स स्मर य सम्यक् हलादिशेषे सति स स्मर य अभ्यासदीर्घः दीर्घोकितः इत्यनेन सा स्मर य सा स्मर्या इति अत्र ज्ञान्तः धातुः भवति। यस्य हलः इति आर्धधातुके परतः स्मर्तव्यः। लटि सा स्मर्यते सा स्मर्येते सा स्मर्यन्ते सा स्मर्यसे सा स्मर्येथे सा स्मर्यध्वे सा स्मर्ये सा स्मर्यावहे सा स्मर्यामहे लिटि तत्र विक्रीलिटि सा स्मरान् चक्रे सा स्मरान् चक्राते सा स्मरान् चक्रिरे सा स्मरान् चक्रिषे सा स्मरान् चक्राथे सा स्मरान् चक्रिड्वे सा स्मरान् चक्रे सा स्मरान् चक्रिवहे सा स्मरान् चक्रिमहे भुविलिटि सा स्मरां बभूव सा स्मरां बभूवतुः सा स्मरां बभूवुः सा स्मरां बभूविध सा स्मरां बभूवथुः सा स्मरां बभूव सा स्मरां बभूव सा स्मरां बभूविव सा स्मरां बभूविम असिलिटि सा स्मरामासा सा स्मरामासतुः सा स्मरामासुः सा स्मरामासिथ सा स्मरामासथुः सा स्मरामास सा स्मरामासा सा स्मरामासिव सा स्मरामासिम लुटि सा स्मरिता सा स्मरितारौ सा स्मरितारः सा स्मरितासे सा स्मरितासाथे सा स्मरिताध्वे सा स्मरिताहे सा स्मरितास्वहे सा स्मरितास्महे लृटि सा स्मरिष्यते सा स्मरिष्येते सा स्मरिष्यन्ते सा स्मरिष्यसे सा स्मरिष्येथे सा स्मरिष्यध्वे सा स्मरिष्ये सा स्मरिष्यावहे सा स्मरिष्यामहे लोटि सा स्मर्यतां सा स्मर्येतां सा स्मर्यन्तां सा स्मर्यस्व सा स्मर्येथां सा स्मर्यध्वं सा स्मर्यै सा स्मर्यावहै सा स्मर्यामहै लङि असा स्मर्यता असा स्मर्येताम् असा स्मर्यन्त असा स्मर्यथाः असा स्मर्येथाम् असा स्मर्यध्वम् असा स्मर्ये असा स्मर्यावहि असा स्मर्यामहि विधिनि सा स्मर्येत सा स्मर्येयातां सा स्मर्येर्न् सा स्मर्येथाः सा स्मर्येयाथां सा स्मर्येध्वं सा स्मर्येय सा स्मर्येवहि सा स्मर्येमहि आशिलिनि सा स्मरिशीष्ट सा स्मरिषीयास्तां सा स्मरिषीर्न् सा स्मरिषीष्ठाः सा स्मरिषीयास्थां सा स्मरिषीध्वं सा स्मरिषीय सा स्मरिषीवहि सा स्मरिषीमहि लुङि
असास्मरिष्टा असास्मरिषे असास्मरिषाताम् असास्मरिषत असास्मरिष्ठाः असास्मरिषाथाम् असास्मरिध्वम् असास्मरिषि असास्मरिष्वहि असास्मरिष्महि लृङि असास्मरिष्यत असास्मरिष्येताम् असास्मरिष्यन्त असास्मरिष्यथाः असास्मरिष्येथाम् असास्मरिष्यध्वम् असास्मरिष्ये असास्मरिष्यावहि असास्मरिष्यामहि। ततः अग्रे कथयति व्याख्या चे क्रियते इति मूले रीङ् ऋतः इति पठितं सूत्रं स्मारितं। ऋतः रीङ् इति आदेशः भवति। सार्वधातुकभिन्नयकारे परतः चौ च परतः ऋकारस्य रीङ् इति आदेशः भवति इत्युक्तम् आसीत् खलु, इति पठितमासीत् खलु। तद्धितेषु क्वचित् इति स्मरामि। अस्तु, चे क्रियते, आम्, तस्य प्रकरणस्य सङ्ख्या अपि कौमुदीसङ्ख्या अपि दत्ता अस्ति मूले। अस्तु, सर्वत्र यच्छत्येव, पठितानां सूत्राणां पठिष्यमाणानां वा कौमुदीसङ्ख्यां सर्वत्र यच्छत्येव। अस्तु, व्याख्याता कथयति कृ य इति स्थिते परत्वात् ऋकारस्य रीङादेशे, नाम गुणात् परत्वात् इति भावः। क्री इत्यस्य द्वित्वे अभ्यासगुणः। क्री य, क्री क्री य, की क्री य, ची क्री य, चि क्री य, चे क्री य, गुणो यङ्लुकोः इति भावः। एवं खलु रूपाणि वदामः। चे क्रियते, चे क्रियते कोऽर्थः? लुक्रियकरणे इति खलु धातु, पुनः पुनः करोति अथवा अतिशयेन करोति इति वा अर्थः, नाम क्रियासमविहारार्थः, क्रियासमविहारार्थः अवगन्तव्यः। चे क्रियते, चे क्रियेते, चे क्रियन्ते, चे क्रियसे, चे क्रियेथे, चे क्रियध्वे, चे क्रिये, चे क्रियावहे, चे क्रियामहे। चे क्रिया इति खलु धातुः जायते। अत्र यस्य हलः इत्यस्य प्रवृत्तिः नास्ति, यतोहि हलः परतः यकारः नास्ति। अस्तु, लिटि, क्रीं लिटि, चे क्रियां चक्रे, चे क्रियां चक्राते, चे क्रियां चक्रिरे, चे क्रियां चक्रिषे, चे क्रियां चक्राथे, चे क्रियां चक्रिड्वे, चे क्रियां चक्रे, चे क्रियां चक्रिवहे, चे क्रियां चक्रिमहे। भूलिटि, चे क्रियां बभूव, चे क्रियां बभूवतुः, चे क्रियां बभूवुः, चे क्रियां बभूविथ, चे क्रियां बभूवथुः, चे क्रियां बभूव, चे क्रियां बभूव, चे क्रियां बभूविव, चे क्रियां बभूविम। असिलिटि, चे क्रियामास, चे क्रियामासतुः, चे क्रियामासुः, चे क्रियामासिथ, चे क्रियामासथुः, चे क्रियामास, चे क्रियामास, चे क्रियामासिव, चे क्रियामासिम। ततः लुटि, चे क्रीयिता, चे क्रीयितारौ, चे क्रीयितारः, चे क्रीयितासे, चे क्रीयितासाथे, चे क्रीयिताद्वे, चे क्रीयिताहे, चे क्रीयितास्वहे, चे क्रीयितास्महे। लृटि, चे क्रीयिष्यते, चे क्रीयिष्येते, चे क्रीयिष्यन्ते, चे क्रीयिष्यसे, चे क्रीयिष्येथे, चे क्रीयिष्यध्वे, चे क्रीयिष्ये, चे क्रीयिष्यावहे, चे क्रीयिष्यामहे। लोटि, चे क्रियतां, चे क्रियेतां, चे क्रियन्तां, चे क्रियस्व, चे क्रियेथां, चे क्रियध्वं, चे क्रियै, चे क्रियावहै, चे क्रियामहै। लङि, अचे क्रियता, अचे क्रियेताम्, अचे क्रियन्त, अचे क्रियथाः, अचे क्रियेथाम्, अचे क्रियध्वम्, अचे क्रिये, अचे क्रियावहि, अचे क्रियामहि। विधिलिङि, चे क्रियेता, चे क्रियेयातां, चे क्रियेरं, चे क्रियेथाः, चे क्रियेयाथां, चे क्रियेध्वम्, चे क्रियेया, चे क्रियेवहि, चे क्रियेमहि। आशीर्लिङि, चे क्रियीषिष्ट, चे क्रियीषीयास्तां, चे क्रियीषीरन्, चे क्रियीषिष्ठाः, चे क्रियीषीयास्थां, चे क्रियीषीढ्वम्, चे क्रियीषीय, चे क्रियीषीवहि, चे क्रियीषीमहि। लुङि, अचे क्रियिष्ट, अचे क्रियिष्ट, अचे क्रियिषाताम्, अचे क्रियिषत, अचे क्रियिष्ठाः, अचे क्रियिषाथाम्, अचे क्रियिढ्वम्, अचे क्रियिषि, अचे क्रियिष्वहि, अचे क्रियिष्महि। लृङि, अचे क्रियिष्यत, अचे क्रियिष्येताम्, अचे क्रियिष्यन्त, अचे क्रियिष्यथाः, अचे क्रियिष्येथाम्, अचे क्रियिष्यध्वम्। पुनः वदामि, अचे क्रियिष्यत, अचे क्रियिष्येताम्, अचे क्रियिष्यन्त,
अचेक्रीष्यथाः अचेक्रीष्येथाम् अचेक्रीष्यध्वम् अचेक्रीष्ये अचेक्रीष्यावहि अचेक्रीष्यामहि इति इमानि अत्र रूपाणि भवन्ति। ततः अग्रे कथयति सुट सञ्चेस्क्रियते सम्परिभ्यां करोतु भूषणे समवाये च इत्यनेन इति शेषः। एवं खलु सम्परिभ्यां करोतु भूषणे पूर्वं पठितमासीत् खलु सुटः विधानम्। अतः तद् सञ्चेक्रिया नाम सम् इति उपसर्गपूर्वकतया तत्र समवाये च इत्यनेन सम्परिभ्यां करोतु भूषणे समवाये च इति आभ्यां सूत्राभ्यां तत्र धातोः द्वितीयः खण्डः यः वर्तते क्री इति, ततः ककारात् पूर्वम् आगत्य सुट् तिष्ठति। तत्र समवाये च इति पठितं खलु, तस्य कः अर्थः? सम्परिपूर्वस्य करोतेः सुट् स्यात् भूषणे सङ्घाते च अर्थः इति। करोतेः सुट् भविष्यति, एवं खलु। अतः करोतेः ककारः यः तस्य एव अत्र सुडागमः सञ्चेस्क्रियते। यस्तु चेस्क्रिय इति सः तु न शुद्धः करोतिः, सः तु ञन्तः वर्तते। अतः एव अभ्यासात् परतः यः करोतेः ककारः तस्मात् पूर्वमागत्य सुट् तिष्ठति इति। यतोहि करोतेः सुडुक्तः वर्तते, एवं खलु। व्याख्याता कथयति सुडिति सम्परिभ्यां करोतु समवाये च इत्यनेन शेषः। अस्तु, भवतु नाम। ततः तत्र रूपाणि वदामः। लटि सञ्चेस्क्रियते सञ्चेस्क्रियेते सञ्चेस्क्रियन्ते सञ्चेस्क्रियसे सञ्चेस्क्रियेथे सञ्चेस्क्रियध्वे सञ्चेस्क्रिये सञ्चेस्क्रियावहे सञ्चेस्क्रियामहे। लिटि सञ्चेस्क्रियाञ्चक्रे सञ्चेस्क्रियाञ्चक्राते सञ्चेस्क्रियाञ्चक्रिरे सञ्चेस्क्रियाञ्चक्रिषे सञ्चेस्क्रियाञ्चक्राथे सञ्चेस्क्रियाञ्चक्रिड्वे सञ्चेस्क्रियाञ्चक्रे सञ्चेस्क्रियाञ्चक्रिवहे सञ्चेस्क्रियाञ्चक्रिमहे। भुविलिटि सञ्चेस्क्रियां बभूव सञ्चेस्क्रियां बभूवतुः सञ्चेस्क्रियां बभूवुः सञ्चेस्क्रियां बभूविथ सञ्चेस्क्रियां बभूवतुः सञ्चेस्क्रियां बभूव सञ्चेस्क्रियां बभूव सञ्चेस्क्रियां बभूविव सञ्चेस्क्रियां बभूविम। असिलिटि सञ्चेस्क्रियामास सञ्चेस्क्रियामासतुः सञ्चेस्क्रियामासुः सञ्चेस्क्रियामासिथ सञ्चेस्क्रियामासतुः सञ्चेस्क्रियामास सञ्चेस्क्रियामास सञ्चेस्क्रियामासिव सञ्चेस्क्रियामासिम। लुटि सञ्चेस्क्रियिता सञ्चेस्क्रियितारौ सञ्चेस्क्रियितारः सञ्चेस्क्रियितासे सञ्चेस्क्रियितासाथे सञ्चेस्क्रियिताद्वे सञ्चेस्क्रियिताहे सञ्चेस्क्रियितास्वहे सञ्चेस्क्रियितास्महे। लृटि सञ्चेस्क्रियिष्यते सञ्चेस्क्रियिष्येते सञ्चेस्क्रियिष्यन्ते सञ्चेस्क्रियिष्यसे सञ्चेस्क्रियिष्येथे सञ्चेस्क्रियिष्यध्वे सञ्चेस्क्रियिष्ये सञ्चेस्क्रियिष्यावहे सञ्चेस्क्रियिष्यामहे। लोटि सञ्चेस्क्रियतां सञ्चेस्क्रियेतां सञ्चेस्क्रियन्तां सञ्चेस्क्रियस्व सञ्चेस्क्रियेथां सञ्चेस्क्रियध्वं सञ्चेस्क्रियै सञ्चेस्क्रियावहै सञ्चेस्क्रियामहै। लङि समचेस्क्रियता समचेस्क्रियेतां समचेस्क्रियन्ता समचेस्क्रियथाः समचेस्क्रियेथां समचेस्क्रियध्वं समचेस्क्रिये समचेस्क्रियावहि समचेस्क्रियामहि। विधिलिङि सञ्चेस्क्रियेता सञ्चेस्क्रियेतां सञ्चेस्क्रियेयातां सञ्चेस्क्रियेरन् सञ्चेस्क्रियेथाः सञ्चेस्क्रियेयाथां सञ्चेस्क्रियेध्वं
संचेस्क्रियेया संचेस्क्रियेवहि संचेस्क्रियेमहि आशीलिङ्गि संचेस्क्रियिषेष्ठ संचेस्क्रियिषीयास्तां संचेस्क्रियिषीढ्वं संचेस्क्रियिषीय संचेस्क्रियिषीवहि संचेस्क्रियिषीमहि आशीलिङ्गि नैव अधुना आशीलिङ्गि उक्तानि समचेस्क्रियिष्टा समचेस्क्रियिषातां समचेस्क्रियिषता समचेस्क्रियिष्ठाः समचेस्क्रियिषाधां समचेस्क्रियिढ्वं समचेस्क्रियिषि समचेस्क्रियिष्वहि समचेस्क्रियिष्महि लृङि समचेस्क्रियिष्यत समचेस्क्रियिष्यतां समचेस्क्रियिष्यन्त समचेस्क्रियिष्यथाः समचेस्क्रियिष्येधां समचेस्क्रियिष्यध्वं समचेस्क्रियिष्ये समचेस्क्रियिष्यावहि समचेस्क्रियिष्यामहि मध्यम प्रथमपुरुषस्य द्विवचने समचेस्क्रियिष्येताम् इति एवं खलु इति इमानि अत्र रूपाणि भवन्ति। ततः लृटि लुङि समचेस्क्रियिष्ट लृङि समचेस्क्रियिष्यत समचे एवम् इमानि उक्तानि समीचीनं। ततः अग्रे कश्चन विशेषः उच्यमानः वर्तते। आम् शिचक्षरणे इति धातोः विषये कश्चन विशेषः उच्यमानः वर्तते। षत्वनिषेधः कश्चन उच्यमानः वर्तते। पठामः। सिचो यङि इत्यस्ति। तत्र सिचः इति षष्ठ्यन्तं भवति। षष्ठीविभक्तेः एकवचनान्तं। यङि इति सप्तम्यन्तं। व्याख्याता कथयति सहेसाडस्सः इत्यतः सः इति षष्ठ्यन्तमनुवर्तते। मूर्धन्यः इत्यधिकृतं। ततः नरपर कथमस्ति समग्रं सूत्रं नरपर सृपि सृजि स्पृशि स्पृहि सवनादीना इत्यतः नेत्यनुवर्तते। तदाह सिच इति सूत्रार्थः द्रष्टव्यः। सिचः सस्य शोनस्य आद्यङि नाम तदेव आदेशप्रत्यययोः इत्यनेन प्राप्तं षत्वम् अत्र निषिध्यते इति तदेव उच्यते अग्रे निषेसिच्यते। व्याख्याता कथयति उपसर्गात् सुनोति सुवति इति स्थादिष्वभ्यासेन चाभ्यासस्य इति च षत्वमनेन निषिध्यते। आदेशप्रत्ययोः इति न क्षन्तव्यः। उपसर्गात् सुनोति सुवति इति अपि च स्थादिष्वाभ्यासेन चाभ्यासस्य एवं खलु। नि उपसर्गपूर्वकतया शिच् भवति। धात्वादेशः सः सिच् यङ् सिच् सिच् यङ् सि सिच् यङ् से सिच् यङ् नि से सिच् यङ् अत्र प्राप्तं षत्वम् एतेन निषिध्यते। रूपाणि वदामः। लटि निषेसिच्यते निषेसिच्येते निषेसिच्यन्ते निषेसिच्यसे निषेसिच्येथे निषेसिच्यध्वे निषेसिच्ये निषेसिच्यावहे निषेसिच्यामहे लिटि क्रिङि लिटि निषेसिचाञ्चक्रे निषेसिचाञ्चक्राते यस्य हलः इति भवति अत्र। निषेसिचाञ्चक्रिरे निषेसिचाञ्चक्रिषे निषेसिचाञ्चक्राथे निषेसिचाञ्चक्रिड्वे निषेसिचाञ्चक्रे निषेसिचाञ्चक्रिवहे निषेसिचाञ्चक्रिमहे बहुलिटि निषेसिचां बभूव निषेसिचां बभूवतुः निषेसिचां बभूवुः निषेसिचां बभूविध निषेसिचां बभूवतुः निषेसिचां बभूव निषेसिचां बभूव निषेसिचां बभूविव निषेसिचां बभूविव असिलिटि निषेसिचामास निषेसिचामासतुः निषेसिचामासुः निषेसिचामासिथ निषेसिचामासतुः निषेसिचामासा निषेसिचामास निषेसिचामासिव निषेसिचामासिम लुटि निषेसिचिता निषेसिचितारौ निषेसिचितारः निषेसिचितासे निषेसिचितासाथे निषेसिचिताध्वे निषेसिचिताहे निषेसिचितास्वहे निषेसिचितास्महे लृटि
निसेसिचिष्यते निसेसिचिष्येते निसेसिचिष्यन्ते निसेसिचिष्यसे निसेसिचिष्येथे निसेसिचिष्यद्ध्ये निसेसिचिष्ये निसेसिचिष्यावहे निसेसिचिष्यामहे। लोटी निसेसिच्यतां निसेसिच्येतां निसेसिच्यन्तां निसेसिच्यस्व निसेसिच्येधां निसेसिच्यध्वं निसेसिच्ची निसेसिच्यावहै निसेसिच्यामहै। लङि न्यसेसिच्यता न्यसेसिच्येतां न्यसेसिच्यन्ता न्यसेसिच्यथाः न्यसेसिच्येधां न्यसेसिच्यध्वं न्यसेसिच्ये न्यसेसिच्या वही न्यसेसिच्यामहि। एवं खलु विधिनी निसेसिच्येत् निसेसिच्येतां निसेसिच्येरन् निसेसिच्येधाः निसेसिच्येधां निसेसिच्येध्वं निसेसिच्ये निसेसिच्या वही निसेसिच्यामहि। आशीर्लिङ्गि निसेसिचिशीष्ट निसेसिचिशीयास्तां निसेसिचिषीरन् निसेसिचिषीष्ठाः निसेसिचिषीयास्तां निसेसिचिषीध्वं निसेसिचिषीय निसेसिचिषीवहि निसेसिचिषीमहि। लुङि न्यसेसिचिष्ट न्यसेसिषातां न्यसेसिचिष्ट न्यसेसिचिषातां न्यसेसिचिषता न्यसेसिचिष्ठाः न्यसेसिचिषातां न्यसेसिचिध्वं न्यसेसिचिषि न्यसेसिचिष्वहि न्यसेसिचिष्महि। लृङि न्यसेसिचिष्यता न्यसेसिचिष्येतां न्यसेसिचिष्यन्ता न्यसेसिचिष्यथाः न्यसेसिचिष्येथां न्यसेसिचिष्यध्वं न्यसेसिचिष्ये न्यसेसिचिष्यावहि न्यसेसिचिष्यामहि इति इमानि अत्र रूपाणि भवन्ति। अग्रे कुशब्दे कुङ्शब्दे कुशब्दे कुङ्शब्दे इति भुवादिषु धातवः पठिताः तुदादौ अपि। तत्र कुत्वनिषेधः कश्चन उच्यमानः वर्तते। सूत्रं पठामः। न कवतेर्यङि इत्यस्ति। न इति अव्ययं भवति। कवतेः इति स्थिपानिर्देशः कृतः भवति। षष्ठ्यन्तं षष्ठीविभक्तेः एकवचनान्तं तत्पदं यङि इति सप्तम्यन्तं। व्याख्याता कथयति अत्र लोपोऽभ्यासस्य इत्यतः अभ्यासस्य इति कुहोश्चुः इत्यतः चुरिति च अनुवर्तते इति मत्वा आह। किमाह यदाह तदर्थं सूत्रार्थः द्रष्टव्यः। कवतेः अभ्यासस्य च्युत्वं न स्याद्यङि। एवं खलु नाम तदेव प्रकृते कुहोश्चुः इत्यनेन यच्चुत्वं प्राप्तं भवति तस्य निषेधः क्रियते। कु इति भवति खलु यङ् कु कु यङ् को कु यङ् गुणो यङ् लुकोः। ततः कुहोश्चुः इत्यनेन यच्चुत्वं प्राप्तं भवति तस्य न कवतेर्यङ् इत्यनेन निषेधः क्रियते। सम्यक्। अतः कोकूया इति यङन्तः धातुः सम्पद्यते। अस्य रूपाणि वदामः। कोकूयते कोकूयेते कोकूयन्ते कोकूयसे कोकूयेथे कोकूयद्ध्ये कोकूये कोकूयावहे कोकूयामहे। लिटि कृञिलिटि कोकूयाञ्चक्रे कोकूयाञ्चक्राते कोकूयाञ्चक्रिरे कोकूयाञ्चक्रिषे कोकूयाञ्चक्राथे कोकूयाञ्चक्रिभ्वे कोकूयाञ्चक्रे कोकूयाञ्चक्रिवहे कोकूयाञ्चक्रिमहे। ततः आम् भुविलिटि कोकूयां बभूव कोकूयां बभूवतुः कोकूयां बभूवुः कोकूयां बभूविध कोकूयां बभूवथुः कोकूयां बभूव कोकूयां बभूव कोकूयां बभूविव कोकूयां बभूविम। असिलिटि कोकूयामास कोकूयामासतुः कोकूयामासुः कोकूयामासिथ कोकूयामासथुः कोकूयामास
कोकूयामास कोकूयामासीव कोकूयामासीम लुटि कोकूयिता कोकूयितारो कोकूयितारः कोकूयिता से कोकूयिता साथे कोकूयिताध्य कोकूयिताहे कोकूयितास्वहे कोकूयितास्महे ततः विधि नैव लृट् लकारे कोकूयिष्यते कोकूयिष्येते कोकूयिष्यन्ते कोकूयिष्यसे कोकूयिष्येथे कोकूयिष्यध्वे कोकूयिष्ये कोकूयिष्यावहे कोकूयिष्यामहे लोटि कोकूयतां कोकूयेतां कोकूयन्तां कोकूयस्व कोकूयेधां कोकूयध्वं कोकूयै कोकूयावहै कोकूयामहै लङि अकोकूयता अकोकूयेताम् अकोकूयन्ता अकोकूयथाः अकोकूयेधाम् अकोकूयध्वम् अकोकूये अकोकूयावहि अकोकूयामहि विधिनिः कोकूयेता कोकूयेयातां कोकूयेरन् कोकूयेथाः कोकूयेयाथां कोकूयेध्वं कोकूयेया कोकूयेवहि कोकूयेमहि आशिनिः कोकूयिषीष्ठ कोकूयिषीयास्तां कोकूयिषीरन् कोकूयिषीष्ठाः कोकूयिषीयास्थां कोकूयिषीध्वं कोकूयिषीय कोकूयिषीवहि कोकूयिषीमहि लङि अकोकूयिष्ठ अकोकूयिषाताम् अकोकूयिषत अकोकूयिष्ठाः अकोकूयिषाथाम् अकोकूयिध्वम् अकोकूयिषी अकोकूयिष्वहि अकोकूयिष्महि लृङि अकोकूयिष्यत अकोकूयिष्येताम् अकोकूयिष्यन्त अकोकूयिष्यथाः अकोकूयिष्येथाम् अकोकूयिष्यध्वम् अकोकूयिष्ये अकोकूयिष्यावहि अकोकूयिष्यामहि इति रूपाणि अत्र भवन्ति। अत्र अग्रे उच्यते व्याख्याता कथयति ननु कोर्यङि इत्येव सिद्धे ष्टिपानिर्देशो व्यर्थित्यत आह नाम ष्टिपानिर्देशः कुतः कवतेर्यङि इति कुतः कथयति कौति कुवत्योस्तु चोकूयते कथयति शपानिर्देशार्थं कवतिग्रहणम् एवं खलु शपानिर्देशार्थं कवतिग्रहणम् इति खलु नाम ष्टिपि परतः शप् विकरणं भवति खलु अतः कवतिः इति ष्टिबन्तः प्रयोगः सिद्ध्यति खलु सूत्रे यः प्रयुक्तः कथयति तेन कुशब्दे इति लुगुविकरणस्य ष्टिपि परतः लुगुविकरणत्वं यदि भवति तदा तु कौति इति भवेत् एवं खलु कौतेर्यङि इति वक्तव्यं स्यात् कुंशब्दे इति शविकरणस्य तौदादिकः यदि स्यात् च ग्रहणं न लभ्यते इति भावः कुंशब्दे इति तौदादिकस्य ग्रहणं कुतः न लभ्यते तत्र आं गुणः न भवति खलु तत्र कु अति कुवति इति ओनादेशः भवति खलु कवति तु शपि सति एव भवति एवं किल तथैव किल शविकरणस्य तु कुवति कुवतः कुवन्ति इति रूपाणि किल पठितानि कुवते कुवेते कुवन्ते एवमेव अतः एतौ द्वौ अपि यत्र वारितौ भवतः ष्टिपानिर्देशेन अतः शब्विकरणभिन्नः यः धातुः तत्र कुत्वं भवत्येव इति भावः अग्रे कथयति न च कोरित्युक्तेपि दीर्घान्तस्य शविकरणस्य न ग्रहणप्रसक्तिरिति शङ्क्यम् ओ तर्हि शब्विकरणः दीर्घान्तः तु नास्ति खलु कुङ् इत्येव खलु पठ्यते अस्तु तर्हि अन्यत्र स्याद् वा इति अस्तु किं कथयति न च कोः इत्युक्ते दीर्घान्तस्य शविकरणस्य न ग्रहणप्रसक्तिरिति शङ्क्यं तुदादौ कुङ्शब्दे इति ह्रस्वान्तपाठस्य एवमेवमेव नाम दीर्घान्तः तु नास्ति एव भोः तत्र ह्रस्वान्त एव अस्ति अग्रे कथयति वस्तुतस्तु न्यायसम्मते तौदादिके अस्य अप्रवृत्तेः अप्रवृत्तिरेव फलम्
न तत्र इदं न प्रवर्तते। लघुविकरणयोः लघुविकरणस्यैव ग्रहणम् इति लघुविकरणस्य ग्रहणनिवृत्तिरिति बोध्यम्। अलघुविकरणयोः अलघुविकरणस्यैव ग्रहणम्। अलघुविकरणं तु भौवादिकमेव भवति, न तु तौदादिकम् इति भावः। अतः तत्र तु कुत्वं भवत्येव, तत्र तु चोकूयते इत्यादीनि रूपाणि भवन्ति। तानि रूपाणि वयम् अग्रिमे पाठे पठिष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। श्रौत्रार्हन्ति चणैरुण्णैर्महर्षिभिरहर्दिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्ययार्थकथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च अस्माकं क्रमे यङ् प्रकरणस्यास्य तिङन्ते यङ् प्रकरणस्यास्य अयं चतुर्थः पाठः सम्पन्नताङ्गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।